सर्वेभ्यः नमो नमः। ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं तस्मै श्रीगुरवे नमः। मन्त्रस्थाः महानुभावाः श्रीमान् तन्मय महोदयः, ओम बैजाला महोदयः एवं सर्वे कार्यकर्तारः बन्धुभगिन्यस्य सुविधार्थिनश्च बालकाः अबालवृद्धाः सर्वेपि यत्र हि उपस्थिताः सन्ति तेषां सर्वेषां स्वागतं व्याहरामि। संस्कृतसम्भाषणशिबिरस्य समापनकार्यक्रमः अस्ति, अतः 7 दिनानि सर्वे पठितवन्तः खलु? सम्यक्रीत्या पठितवन्तः? तदर्थमेव तु अत्र आगत्य भवन्तः सर्वे वक्तुं समर्थाः सन्ति। किन्तु 7 दिनानन्तरम् अभ्यासः कथं तद्विचारणीयम् अस्माभिः। इतः गृहगमनानन्तरं वयम् अभ्यासं कथं करिष्यामः इति किञ्चित् चिन्तनीयमस्ति। भवतां सर्वेषां मनसि तादृशं चिन्तनम् इदानीं जायमानमस्ति। मनसि किञ्चित् एतत् सर्वं वयं विचारयामः। तर्हि अभ्यासः कथम्? अहम् एकाकी अस्मि गृहे, तर्हि अहम् अभ्यासं कथं करोमि? यदि अभ्यासार्थम् अन्यः जनः अपेक्षितः, तर्हि यदि अन्यः जनः नास्ति तर्हि अभ्यासः कथम्? तर्हि एतत् सर्वं विचार्य वयं किञ्चित् इदानीं चिन्तनमेव कुर्मः। अस्माकं साप्ताहिकं सम्मेलनं भवति, तत्र वयं संलग्नाः भवामः। अनेन किं भविष्यति? न्यूनातिन्यूनं सप्ताहे एकवारं तु वयं तत्र मिलामः। अस्माकम् एतत् सम्भाषणं यदस्ति, सम्भाषणकौशलम् अस्माभिः यत् प्राप्तमस्ति तस्य पुनरावर्तनं भविष्यति। अस्माकम् अभ्यासः अग्रे गमिष्यति। पुनः एवं नास्ति वयं सत्यं परम धीमहि, मुझे नहीं आता है इसलिए मैं नहीं बोलूंगा, ऐसा नहीं सोचना है। सामने वाले को आता है, नहीं आता है, हमको बोल देना है। तर्हि तथा चिन्तयन्तु। वक्तव्यम्। अस्माकं केचित् कार्यकर्तारः भवन्ति, बस् याने गच्छन्ति खलु, तर्हि एकः अग्रे गच्छति, एकः पृष्ठे गच्छति, स्थानमस्ति तथापि पुनः वदति भोः चीटिकां न स्वीकरोतु, अहं स्वीकरोमि। सः वदति न न भवान् चीटिकां न स्वीकरोतु, अहं स्वीकरोमि। तर्हि जनाः चिन्तयन्ति संस्कृतं वदन्ति खलु। पुनः आगत्य पृच्छन्ति, अरे भई तमे संस्कृत बोलो छो? हाँ, वयं वदामः। तर्हि तत्र संस्कृत भाषायाम् इदानीं वयम् इंग्लिश् अपि वदामः, तर्हि तत् शुद्धमेव वदामः इति न चिन्तयन्तु। अमेरिकन् जनाः अथवा तु यत्र आङ्ग्लभाषा चलति ते जनाः शुद्धम् इंग्लिश् वदन्ति इति न चिन्तयन्तु। तद्वत् अस्माभिः अपि एतद् आचरणीयं, करणीयं, वक्तव्यं विना संकोचं वक्तव्यं। संकोचः किमर्थम्? यदि सः जानाति तर्हि सः जानाति, सः न वदिष्यति किमपि। न जानाति तर्हि तु अस्माकं दुकान चलति एव, तर्हि तु चिन्ता एव नास्ति। तर्हि क्षोभः मास्तु, वक्तव्यं। यत्किमपि फाटेलो तुटेलो यत्किञ्चिदपि किन्तु वक्तव्यं। जनानां मनसि तद् भवतु। प्रथमं संस्कृतं, पुनः सर्वे जनाः शृण्वन्ति। कारणं नूतनमस्ति। इदानीम् अस्माकं गुजराते अथवा तु वयं यस्मिन् परिसरे वसामः तत्र भाषात्रयमस्ति। एकं गुजराती, द्वितीयं हिन्दी, तृतीयम् इंग्लिश्, अधिकाधिकं संस्कृतं नास्ति। भवन्तः गृहे एकं कार्यं कुर्वन्तु। एकस्मिन् कर्गदे संस्कृतगृहम् इति लिखित्वा स्थापयतु। केवलमेकं कार्यं कुर्वन्तु। जनाः आगत्य किमपि नूतनं पश्यन्ति कि संस्कृतगृहम्, अत्र किमपि नूतनं भविष्यति, शक्यमस्ति।
यत्र कुत्रचिदपि गच्छामः वयं यत् जानीमः, गुजराती मध्ये अपि अस्माकं गृहे, विद्यालये, अस्माकं कार्यालयः अस्ति, यत्र कुत्रचित् अपि वयं पश्यामः, आपण आवकारो तो आपीए છીએ ને બધાને, तर्हि किम्, अरे महोदय आगच्छतु, केवलं तद् वक्तव्यम्, आगच्छतु, तावत् वयं जानीमः एव, उपविशतु, आगच्छतु। अस्माकं संघस्य ये केऽपि कमाण्ड्स् सन्ति खलु, प्रार्थनातः ये केऽपि कमाण्ड्स्, तत्सर्वं संस्कृते एव अस्ति। ये केऽपि आदेशाः सन्ति संस्कृते एव। आगच्छतु, उपविशतु, जलं स्वीकरोतु, तत्सर्वं वक्तव्यं यत्र कुत्रचित् अपि गच्छामः। यदि मया सह कोऽपि अस्ति, सः न जानाति तर्हि अपि वक्तव्यं, सः अपि जानीयात्, केवलं वक्तव्यं। तर्हि एषः एकः मार्गः, अस्माकम् अभ्यासः अस्ति। वयं स्वार्थिनः भवामः अत्र संस्कृतपठने, संस्कृतस्य अभ्यासार्थम्। इदानीं वर्गात् पूर्वमेव, अस्माकं कार्यक्रमात् पूर्वम् आगत्य अहं किञ्चित् दृष्टवान् आसम्। यैः जनैः शिबिरबिन्दूनां अत्र पाठनं करणीयमासीत्, ते जनाः चिन्तिताः आसन्। मया एतद् वक्तव्यमस्ति, एतस्य अनन्तरम् एतदस्ति, अत्र किं वक्तव्यमस्ति, अत्र किञ्चित्, तर्हि चिन्तनम् आरब्धम् अस्ति। तत् चिन्तनम् अस्माभिः त्यक्तव्यं नास्ति। साप्ताहिकमेलनम् आगच्छन्तु, परस्परं दूरभाषेण, चलदूरवाणी एतेन वार्तालापं कुर्वन्तु। अन्येन सह एकाकी भवामः बस् याने, किञ्चित् उच्चैः वदामः, अरे भवान् तत्र किं करोति, अरे अहं तु बस् याने अस्मि। बस् जनानां श्रवणे भविष्यति, अस्माकम् अभ्यासः भविष्यति। अत्र प्रायशः प्रौढजनाः सन्ति अस्मिन् वर्गे, बालकानामपि तादृशः अभ्यासः भवति। भवन्तः गृहे यथा वदन्ति, ते भवतां गृहे परिसरे ये केऽपि बालकाः अपि सन्ति, तेऽपि श्रवणं करिष्यन्ति। तर्हि तेषां श्रवणसंस्कारः जायते, अस्माकं सम्भाषणसंस्कारः जायते, तर्हि तदपि शक्यमस्ति। पुनश्च महोदयैः यथा उक्तं, संस्कृते ज्ञानस्य विशालः भण्डारः वर्तते। अत्रत्यानि पुस्तकानि यानि कानि अपि सन्ति, तेषां मूलं यदि वयं गच्छामः तर्हि एका उक्तिः अस्ति, यन्न भारते तन्न भारते, यत् भारते न तद् विश्वे कुत्रापि नास्ति। अर्थात् महाभारतस्य कृते एतत् वाक्यमस्ति, किन्तु भारते यद् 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 अस्ति, इदानीमेव मया कस्यचित् सङ्घजनस्य एव तत्र पाञ्चजन्यमध्ये एकं श्रुतं, फेस्बुक् तस्य उपरि। तर्हि इनोवेशन्स् या यत्किमपि नूतनम् अस्माभिः दृश्यते, तत् सर्वं यदि वयं पश्यामः तर्हि भारतीयजनेन एव तस्य शोधः कृतमस्ति। अर्थात् माइंड पावर ऑलवेज भारतीयानामेव अस्ति। तर्हि तदनुगुणं यदि वयं संस्कृत्याः रक्षणं, महोदय उक्तवान्, पञ्चविधं ध्यानम् अस्माभिः रक्षणीयमस्ति, परिवारप्रबोधनस्य अपि कार्यक्रमाः भवन्ति, तर्हि तन्मध्ये अपि एतत् सर्वम् आगच्छति। किन्तु अस्माकं तु लक्ष्यं किमस्ति, इदानीं वयं संस्कृते स्मः, अहं संस्कृतेन सम्भाषणं करोमि, अन्यान् प्रेरयामि, अहं स्वयम् एतेन मार्गेण गच्छामि, अन्यान् अपि योजयामि, अहं स्वयं तत्र तस्मिन् मार्गे युक्तो भवामि। अनेन किं भविष्यति, एकं चिन्तनम् आरप्स्यते, चिन्तनानन्तरं वयं तु तथा चिन्तयामः, इदानीं श्रीमद्भगवद्गीता मया पठनीया अस्ति, रामायणं मया संस्कृते पठनीयमस्ति, तर्हि तन्निमित्तम् अस्माकं सामान्यः अभ्यासः आवश्यकः। तन्निमित्तं सम्भाषणमिति प्रप्रथमं सोपानमस्ति, तस्मिन् सोपाने वयम् आरूढाः। इदानीम् अग्रे एव गन्तव्यमस्ति, श्रेणिः अस्ति, किञ्चित् शनैः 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 शनैः। एवं च अस्माकं यादृशी क्षमता तथा नास्ति। एकः जनः 60 वर्षानन्तरं दुनिया जगत् भ्रमणार्थं चिन्तितवान्,
तस्य समीपे किमपि न आसीत्, न धनम् आसीत्, किन्तु एकः सुष्ठु वक्ता आसीत्। तस्य नाम कदाचित् अहं विस्मृतं वा। सः विविधेषु देशेषु गच्छति, तत्र अस्माकं व्याख्यानानि, तस्य व्याख्यानानि करोति, तस्मात् धनं प्राप्नोति, पुनः अन्यदेशं गच्छति। अर्थात् वयं साधनसम्पन्नाः स्मः। साधनार्थं किम्? अस्माकं वाणी, श्रवणार्थं कर्णं, बस्। तेनैव कार्यं सुलभं भवति। तेन मार्गेण वयं यदि गच्छामः तर्हि शास्त्राभ्यासपर्यन्तं संस्कृतभारत्याः लक्ष्यमस्ति। विविधेषु शास्त्रेषु अपि अस्माकम् अन्ततो गत्वा तत् किम् उच्यते, तलस्पर्शि ज्ञानं यदि वयं चिन्तयामः तर्हि तदपि शक्यमस्ति। संस्कृतभारत्याः एषः उपक्रमः अस्ति। जनाः संस्कृतसम्भाषणवर्गं प्रति आगच्छन्ति। संस्कृतसम्भाषणवर्गानन्तरं तेषां शनैः शनैः प्रशिक्षणं भवति। एवं च अग्रे गत्वा ते शास्त्रविदः अपि भवन्ति। अस्माकम् एकः कार्यकर्ता अस्ति, सः 12 कक्षापर्यन्तं पठितवान् अस्ति, किन्तु गुजरातस्य अग्रगण्य व्याकरणज्ञाः सन्ति, तेषु तस्य नाम वर्तते। संस्कृतभारत्याम् आगत्य एव तेन अभ्यासः कृतः अस्ति। तर्हि औपचारिकं यदि शिक्षणं कदाचित् न्यूनमपि अस्ति चेदपि चिन्ता नास्ति। संस्कृतभारती अस्माकं कृते एव अस्ति। वयम् अस्मिन् सङ्घटने यदि दीर्घकालपर्यन्तं भवितुम् इच्छामः तर्हि सम्भाषणमेव एतस्य मार्गः अस्ति। महिलाः यत्र भवन्ति तत्र ताः एकं द्वितीयमपि कर्तुं शक्नुवन्ति। वै मने 5 श्लोको आवडे छे, अहम् एतत् सर्वं जानामि लघु लघु, तर्हि बालकेन्द्रं चालयितुं शक्नुवन्ति। मम अपार्ट्मेण्ट् अस्ति, तन्मध्ये 5-10-20 बालकाः सन्ति। सप्ताहे एकवारं समयः अस्माकं तान् बालकान् आहूय संस्कृतबालकेन्द्रं, तान् बालकान् न अधिकं पालनीयं, श्लोकद्वयं, कानिचित् लघु लघु वाक्यानि, संस्कृतबालकेन्द्रम्। अर्थात् प्रचार प्रसारस्य अपि कार्यं वयं कर्तुं शक्नुमः। तेन अस्माकम् अभ्यासः वर्धिष्यते। लाभः तु अस्माकमेव अस्ति। अतः वयम् एतादृशैः लघु लघु उपायैः अस्माकम् अभ्यासमपि कुर्मः, अन्यान् कारयामः। पुनश्च साप्ताहिककेन्द्रद्वारा एतेन कार्येण सह सदा सर्वदा भवामः, तेन अस्माकं लाभः अस्ति एव। वयम् अग्रे अभ्यासार्थम् एवमेव पुनः मेलिष्यामः इति उक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्।